ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां विध्यर्थवादयोः क्वचित् वाक्यैकवाक्यत्वमपि स्वीक्रियते। यजमानः प्रस्तरः इत्यादौ यजमानपदेनैव तावत् तत्र प्राशस्त्यादिकं लक्षयित्वा अध्यार्थ अस्त्याख्यातार्थे अन्वयादिकम् उक्त्वापि वाक्यैकविधिना सह वाक्यैकवाक्यतः स्वीकर्तुं शक्यते इत्यंशः दृष्टः। तत्र क्वचित् न भवति। जर्तिलयवाग्वावा जुहुयादित्यत्र वा-शब्देन एकवाक्यत्वं प्रतीयते। एकं वृणीते इत्यादौ विकल्पभिः एकवाक्यत्वम् अवश्यम् अङ्गीकार्यम् इत्येवं तत्र पदैकवाक्यत्वमेव अङ्गीकार्यम् उभयत्र। अतः तत्र वाक्ये एव प्राशस्त्यलक्षणं, पदे प्राशस्त्यलक्षणं नास्ति इत्येवं तत्र निरूपणं कृतमस्ति। तत्र व्याख्यानेपि अंशे अस्माभिः व्याख्यानमपि दृष्टमासीत्। इदानीम् अग्रे ननु एवमपि एकं वृणीते इत्यादौ निरुक्तदोषतादवस्थ्यमेव। व्याख्याने तावत् जरतिलयवाग्वावजुह्यादिति विषयः समाप्तः। एकं वृणीते इति विषयः अवशिष्टः आसीत्। एकं वृणीते इत्यादौ निरुक्तदोषतादवस्थ्यमेव। अत्र पुनः इदानीं वाक्ये लक्षणं स्वीक्रियते, तत् स्वीकर्तव्यमित्येवम् आपतति। तथा सति तत्र वा-शब्दादिकमपि नास्ति। पूर्वोक्तैरीत्या वा-शब्दोऽपि नास्ति। तथा सति अत्र विकल्पादिदोषः अस्ति एव। वाक्यलक्षणं यदि न स्वीक्रियते चेत् एवं तत्र दोषः अस्ति। कथं तथा हि दर्शपूर्णमासयोः श्रूयते आर्षेयं वृणीते, एकं वृणीते, द्वौ वृणीते, त्रीन् वृणीते, न चतुरो वृणीते, न पञ्चाति वृणीते इति। यजमानपूर्वजभूतः पूर्वजभूतः मन्त्रद्रष्टा ऋषिः, तस्य अपत्यमार्षेयः। दर्शपूर्णमासयोः एवं श्रूयते आर्षेयं वृणीते इत्यादि वाक्यानि श्रूयन्ते। तत्र आर्षेः इति शब्दस्य कः अर्थः इति चेत् यजमानपूर्वजभूतः मन्त्रद्रष्टा। यजमानस्य कुले पूर्वं विद्यमानः यः मन्त्रद्रष्टा ऋषिः, तस्य अपत्यमार्षेयः इत्येवं। यजमानकुले पूर्वं विद्यमानः मन्त्रद्रष्टा ऋषिः, तत् ऋषिः तस्य पुत्रपौत्रादयः इत्येवं। तस्य होत्र उच्चारणं वर्णमित्यभिधीयते। तर्हि आर्षेयं वृणीते तादृशपुरुषाणाम् उच्चारणं क्रियते। पुरुषसम्बन्धि शब्दोच्चारणं, तेषां संज्ञायाः उच्चारणं क्रियते इत्येवम्। इदमेव वर्णम् इत्येवम्। आर्षेयं वृणीते इत्यस्य अयमर्थः सम्पन्नः। यजमानपूर्वजभूताः ये मन्त्रद्रष्टारः, तेषाम् अपत्यानां संज्ञानि उच्चारणीयानि इत्येवम्। तत्र एकमेव वर्णविधायकम्, अन्ये तदनुवादाः इत्यविवादम्। तत्र आर्षेयं वृणीते, एकं वृणीते, द्वौ वृणीते, त्रीन् वृणीते, न चतुरो वृणीते, न पञ्चाति वृणीते इत्यस्मिन् स्थले आदिमानि चत्वारि वाक्यानि विधिवाक्यानि, अन्तिमवाक्यद्वयं निषेधवाक्यमिति यद् स्वीक्रियते, एकं तत्र गौरवमस्ति। अतः एकमेव वर्णविधायकमिति स्वीक्रियते। अन्ये तदनुवादाः इत्य अविवादम्। एकस्यैव विधायकत्वम् अन्येषां सर्वेषामपि अनुवादकत्वमित्येव। अन्यथा सर्वेषां विधित्वे वाक्यभेदस्य विकल्पस्य च आपत्तेः। एकं वृणीते इत्यपि विधिः, द्वौ वृणीते इत्यपि विधिः, त्रीन् वृणीते इत्यपि विधिः इति यदि स्वीक्रियते, तर्हि तत्र वाक्यभेदः स्यात्, विकल्पश्च स्यात्। नाम इदानीम् एकवर्णं वा, द्वयोः वर्णं वा, त्रयाणां वर्णं वा इत्येवं विकल्पः स्यात् दृष्टार्थत्वात्। अन्ये अतः किम् अङ्गीकार्यम्? एकः एव विधिः, अन्ये तदनुवादाः इति अवश्यम् अङ्गीकार्यमेव। अतः त्रीन् वृणीते इत्येव विधिः, एकं वृणीते, द्वौ वृणीते इति तु अवयुत्यानुवादः, त्रीन् वृणीते इति विधिर्भवति। तर्हि यजमानस्य आर्षेयभूताः आदिमास्त्रयः ऋषयः, तेषां संज्ञाः उच्चार्यन्ते इत्येवं। त्रयाणामेव तत्र उच्चारणं भवति, अन्येषां न इत्येवम्। तर्हि एकं वृणीते, द्वौ वृणीते इत्यनयोः का गतिः इति चेत् अवयुत्यानुवादः भवतु इत्येवम्। अवयवीभूतद्वादशकपालस्तुत्यर्थम् अष्टकपालादिश्रवणवत्। तत्र जातेष्टौ
वैश्वानरं द्वादशकपालं निरूपेत् पुत्रे जाते इत्येवं द्वादशकपालपुरोडाशः तादृशवैश्वानरेषु अङ्गत्वेन श्रुतः अस्ति। तत्र एवम् अर्थवादाः श्रूयन्ते। यदष्टाकपालो भवति गायत्र्यैवेनं ब्रह्मवर्चसेन पुनाति यन्नवकपालो भवति इत्येवं रीत्या अर्थवादाः श्रूयन्ते। तैः अर्थवादैः कथं स्तुतिः क्रियते इति चेत् वस्तुतः प्रदेयं द्रव्यमस्ति द्वादशकपालभूतः पुरोडाशः। अतः अवयवीभूतद्वादशकपालस्तुत्यर्थम् अष्टाकपालादिश्रवणं तादृश अवयव अष्टाकपालमिति द्वादशकपालस्य अवयवभूतः अस्ति। अतः अवयवद्वारा अवयविनः स्तुतिः तत्र दृष्टा अस्ति। तद्वदत्रापि त्रीन् वृणीते इत्यत्र त्रिषु एकः अन्तर्भूतः अस्ति इति कृत्वा उभोऽपि अन्तर्भूतौ अस्ति इति कृत्वा एवं रीत्या अत्र स्तुतिः कर्तुं शक्यते इत्येवम् इति। न चतुरो वृणीते न पञ्चाति वृणीते इत्यपि त्रित्वमात्रविधानेन चतुरादीनाम् अप्राप्तत्वादेव निषेधे प्रयोजनाभावात् नान्तरिक्षे न दिवीतिवत् नित्यानुवादः त्रित्वस्तुत्यर्थः एव। न चतुरो वृणीते न पञ्चाति वृणीते इत्यनयोः का गतिः निषेधयोः इति चेत् तत्र उच्यते त्रित्वमात्रविधानेन त्रीन् वृणीते इत्येव विधिः। तर्हि चतुर्णां वा पञ्चापेक्षया अतिरिक्तानां वा प्राप्तिरेव नास्ति। अतः त्रित्वमात्रविधानेन चतुरादीनाम् अप्राप्तत्वादेव अन्येषां तावत् तत्र प्राप्तिरेव नास्ति। चतुर्णां वा अथवा षण्णां वा प्राप्तिरेव नास्ति इति कृत्वा प्राप्तिर्नास्ति चेत् पुनः निषेधः वक्तुं कथं शक्यते। अतः निषेधेपि किञ्चित् प्रयोजनं नास्ति। वस्तुतः त्रित्वमात्रविधानेन अन्येषां प्राप्तिर्नास्ति। अतः निषेधः कर्तुं न शक्यते। क्रियते चेदपि प्रयोजनं नास्ति प्रतियोगिनः प्रामाणिकतया प्राप्त्यभावात्। अतः नान्तरिक्षे न दिवि इतिवत् नित्यानुवादः त्रित्वस्तुत्यर्थः एव। नान्तरिक्षे न दिवि चेतव्यः इत्यादि उच्यते। अन्तरिक्षे चयनं न कर्तव्यं, दिवि चयनं न कर्तव्यम्। अपि तु पृथिव्यामेव हिरण्यनिधाय चयनं कर्तव्यम् इत्यादि स्थले तत्र नान्तरिक्षेण दिवि इति यः निषेधः सः नित्यानुवादः एव। यतोहि अन्तरिक्षे चयनं नैव प्राप्तमस्ति वस्तुतः। अतः नान्तरिक्षेण दिवि इतिवत् नित्यानुवादः त्रित्वस्तुत्यर्थः एव। न चतुरो वृणीते न पञ्चाति वृणीते इति त्रित्वस्तुत्यर्थः विधिः इति वक्तुं शक्यते। त्रीन् वृणीते इत्यस्यैव विधित्वे बीजमिदम्। अयमेव विधिः इति कथं निश्चीयते इत्यत्र इदं बीजम् आर्ष्यं वृणीते इति सामान्यं विशेषं प्रति साकाङ्क्षं सत् त्रीन् वृणीते इति विहितत्रित्वेनैव विशेष्यते। अन्यथा त्रित्वश्रुतेरानर्थक्यात् नित्यवत् प्राप्त्यभावेन अनुवादत्व असम्भवात् पाक्षिकानुवादत्वे च नित्यवच्छ्रवणबाधापत्तिः। अत्र त्रीन् वृणीते इत्यस्यैव विधित्वे किं बीजमिति प्रश्ने एवं समाधीयते। आर्षेयं वृणीते इत्यनेन सामान्यतः ऋषिपुत्राणां वर्णं तावत् तत्र कर्तव्यम्, उच्चारणं कर्तव्यम् इत्यंशः अवधारितः अस्ति। इति तु इदं सामान्यमस्ति। आर्ष्यं वृणीते इति तु सामान्यम् अस्ति। विशेषं प्रति साकाङ्क्षं सत् इति विशेषाकाङ्क्षा अस्ति। सामान्यस्य विशेषाकाङ्क्षा भवति। अतः विशेषं प्रति साकाङ्क्षम् अपि अस्ति इदं वाक्यम् आर्ष्यं वृणीते। यतोहि सामान्यमस्ति, अतः विशेषं प्रति साकाङ्क्षमस्ति इति कृत्वा त्रीन् वृणीते इति विहित त्रित्वेनैव विशेष्यते। अतः विशेषं प्रति साकाङ्क्षतत्वात् त्रीन् वृणीते इत्युक्त त्रित्वेनैव तस्याः आकाङ्क्षायाः शमनमित्येवम् अंशः स्वीक्रियते। यदि एवं न स्वीक्रियेत त्रित्वश्रुतेरानर्थक्यात् त्रीन् वृणीते इति अनर्थकं स्यात्। यदि आर्षेयं वृणीते इत्यस्य विशेषाकाङ्क्षायां सत्यम् एकं वृणीते इति यदि विशेषः इति यदि स्वीकृत्य विशेषः इति यदि स्वीक्रियते तर्हि द्वौ वृणीते त्रीन् वृणीते इति एतत् किं स्यात् अनर्थक्यं स्यात् अनयोः वाक्ययोः। किमर्थं नित्यवत् प्राप्त्यभावेन अनुवादत्व असम्भवम्। अनर्थक्यं तत्र एकस्यैव यदि ग्रहणं क्रियते तर्हि द्वयोः वा त्रयाणां वा प्राप्तिरेव नास्ति।
तर्हि विशेषः एकः इदं सर्वमिदम् एकवाक्यतापन्नमिति अङ्गीकार्यम् अन्यथा वाक्यभेदः स्यात्। आर्ष्यं वृणीते इति तु सामान्यं, विशेषः एकं वृणीते इत्यनेन उक्तः अंशः एव विशेषः। तर्हि द्वयोः वा त्रयाणां वा प्राप्तिरेव नास्ति इति कृत्वा द्वौ वृणीते त्रीन् वृणीते इति अत्र अनुवादः न भवति। अतः नित्यवत् प्राप्त्यभावेन नियततया इत्यर्थः। नियततया प्राप्तिरेव नास्ति इति कृत्वा अनुवादः अपि तत्र वक्तुं न शक्यते। अस्तु, पाक्षिकानुवादः कदाचित् प्राप्तं बुद्ध्या एवम् अस्माकं प्रवरत्रयमस्ति, त्रिप्रवरः अस्ति इति कृत्वा प्राप्तिरस्ति इत्यादि उच्यते चेत् तर्हि पाक्षिक अत्र विधितः प्राप्तिर्नास्ति, कदाचित् पक्षे प्राप्तम् इत्याद्युच्यते। पाक्षिकानुवादत्वे च नित्यवच्छ्रवणबाधापत्तिः। नियततया यत् श्रूयते द्वयोः त्रयाणां वा वर्णं तस्य बाधः अङ्गीकार्यः स्यात्। न च आर्षे वाक्येनैव तद्विधानम् एकत्वादयः सर्वेऽप्यर्थवादाः एवेति युक्तमिति वाच्यम्। तथात्वे सामान्यविधिना एकत्वादीनामिव चतुष्षडादीनामपि प्राप्तो तस्मिन् निषेधद्वयकरणेन वाक्यभेदस्य दुर्वारत्वात्। आर्षे वाक्यमेव विधायकवाक्यं भवतु, आर्षेय नाम आर्षेयं वृणीते इत्येव। तर्हि आर्षेयं वृणीते इत्यस्य विधित्वे विशेषाकाङ्क्षा अस्ति किल इति चेत् भवतु यस्य यथा योग्यं तस्य तथा एतत् कर्तव्यम् इत्येवं भवतु। यस्य पुरुषस्य एकप्रवरः वर्तते तत्र एकं वृणीते इति, यस्य प्रवरद्वयमस्ति विप्रवरान्वितत्वमस्ति तस्य पुरुषस्य द्वौ वृणीते इति, यस्य त्रिप्रवरान्वितत्वं वर्तते यजमानस्य तस्य त्रीन् वृणीते इति। अतः एते सर्वेपि इदानीम् अनुवादाः भवन्ति इति वदामः इति शङ्का। न च आर्षे वाक्येनैव तद्विधानं भवतु एकत्वादनः सर्वेऽप्यर्थवादाः एव इति। कस्यचित् एकस्य वर्णं भवति, कस्यचित् यजमानस्य, कस्यचित् यजमानस्य उभयोः वर्णं भवति इत्येवं रीत्या अनुवादः इति वक्तुं शक्यते किल। त्रीन् वृणीते इत्येव किमर्थम् इति चेत् तथात्वे सामान्यविधिना एकत्वादीनाम् इव चतुष्षडादीनामपि प्राप्तो तस्मिन् निषेधद्वयकरणेन वाक्यभेदस्य दुर्वारत्वात्। एकत्वादीनां यथा प्राप्तिः आर्षें वृणीते इत्यनेन तद्वत् चतुर्णां वा षण्णां वा वर्णमपि प्राप्तमेव स्यात्। यस्य यथा योग्यं तस्य तथा प्राप्तिः इत्यनेन चतुर्णां षण्णां वा प्राप्तिरस्ति, अतः प्राप्तो तस्मिन् निषेधद्वयकरणेन वाक्यभेदस्य दुर्वारत्वात्। तर्हि न चतुरो वृणीते न पञ्चाति वृणीते इति निषेधद्वयमप्यङ्गीकार्यं, तथा सति वाक्यभेदः स्यात्। षड्वाक्यानि वर्तन्ते, वाक्यत्रयमिति स्यात्। षड्वाक्यानि नाम षडवान्तरवाक्यानि वर्तन्ते, तत्र एकवाक्यत्वम् इष्यते, तदानीं पृथग् वाक्यत्रयमिति स्यात्। त्रित्वमात्रविधाने तु निरुक्तरीत्या तस्य नित्यानुवादत्वान्न दोषः। त्रित्वमात्रस्य यदि विधानं क्रियते, एकं वृणीते द्वौ वृणीते इत्यनयोः अवयुत्यानुवादरीत्या नियततया प्राप्तिरस्ति त्रित्वे, एकत्वद्वित्वयोः नियततया प्राप्तिरस्ति इति कृत्वा अवयुत्यानुवादः इति युज्यते। चतुर्णां वा षण्णां वा प्राप्तिरेव नास्ति इति कृत्वा न चतुरो वृणीते न पञ्चाति वृणीते इत्यनयोः नित्यानुवादत्वं, निषेधयोः नित्यानुवादत्वमपि वक्तुं शक्यते, अतः श्रमः नास्ति। आर्षें वृणीते इति तु सामान्यमिति, अतः त्रीन् वृणीते इत्येव विधिर्भवतु इत्येव। अतः त्रीन् वृणीते इत्यस्यैव विधित्वात् तदतिरिक्तस्य सर्वस्याप्यर्थवादत्वात् तदेकवाक्यतापन्नत्वात् एकवाक्यतोपपत्तिः सिद्ध्यति। अतः त्रीन् वृणीते इत्येव विधिः, तत्र अतिरिक्तः सर्वमपि वाक्यभूतं वाक्यजातम् अर्थवादः एव। एकवाक्यतापन्नं त्रीन् वृणीते इत्यनेन सह एकवाक्यतापन्नम् इत्येवमस्ति स्थितिः। अतः अत्र एकवाक्यता युज्यते। भवतुक्तरीत्या अनेकाख्यातसत्त्वे वाक्यभेदस्य अदोषत्वात् प्रत्येकम् एकत्वादीनां विधानापत्य निरुक्तसिद्धान्तः भज्येत। भवदुक्तरीत्या इदानीम् आचार्यैः पूज्यपादैः यथा निरूपणं कृतम् आख्यातद्वयसत्त्वे वाक्यभेदस्य न्यायत्वात् यजमानप्रस्तरः इत्यादिषु स्थलेषु वाक्यैकवाक्यता एव भवतु इति अंशः या निरूपितः,
तथा यदि स्वीक्रियते अनेकाख्यातसत्त्वे वाक्यभेदस्य अदोषत्वात् प्रत्येकमेकत्वादीनां विधानं स्यादत्र एकं वृणीते इत्यपि पृथक् विधिः इत्येवं स्यात् तथा सति निरुक्तसिद्धान्तः भज्येत त्रीन् वृणीते इत्येव विधिः इत्यादि सिद्धान्तः तस्य भङ्गः स्यात् न ह्यत्र जर्तिलवाक्ये इव एकवाक्यताप्रयोजकः वा शब्दः अस्ति इत्यतः एकं वृणीते इत्यादावपि प्रथमस्थले यथा निरूपितं जर्तिलिलवाग्वा वाजुः वा शब्दः एव तत्र एकवाक्यत्वतात्पर्यग्राहकः भवति इति तद्वदपि अत्र वक्तुं न शक्यते यतोहि अत्र वा शब्दो नास्ति इति अतः अत्र श्रमः स्यादिति जिज्ञासायां सत्यमुच्यते एकं वृणीते इत्यादौ इत्यादावपि इत्येवं अर्थम् अयमर्थः आख्यातानेकत्वे वाक्यभेदस्य अन्यत्र अदोषत्वेपि प्रकृते वाक्यभेदो नेष्टः अन्यथा एकत्वद्वित्वादीनां सर्वेषामपि शास्त्रविहितत्वात् विकल्पापत्तेः अतः अत्र विकल्पापादकत्वात् वाक्यभेदस्य अयुक्तत्वात् गत्यन्तराभावात् त्रीन् वृणीते इति विध्यतिरिक्तस्य सर्वस्यापि स्तुतिलक्षकत्वाश्रयणेन तस्य पदैकवाक्यतया विध्यन्वयात् एकवाक्यत्वं सम्पादनीयम् इति एवम् अभिप्रायः अस्ति इति तदाह विधायकतयेति आख्यातानेकत्वे वाक्यभेदस्य अदोषत्वमिति सर्वत्र न सार्वत्रिकं न अपितु स्थलविशेषेण अतः वाक्यभेदस्य अन्यत्र अदोषत्वे इति अन्यस्मिन् स्थले सः दोषाय न भवति चेदपि प्रकृते वाक्यभेदः नेष्टः अन्यथा एकत्वद्वित्वादीनां सर्वेषामपि शास्त्रविहितत्वात् विकल्पापत्तेः एतेषां सर्वेषामपि इदानीं वाक्यभेदः इष्यते वाक्यभेदः इष्यते नाम भिन्नं भिन्नं वाक्यमित्युच्यते भिन्नवाक्यत्वं यदि इष्यते तर्हि तत्र एकत्वं वा द्वित्वं वा सर्वमपि शास्त्रप्राप्तमिति स्यात् तथा सति विकल्पः आपद्येत अतः अत्र विकल्पापादकत्वात् वाक्यभेदस्य अयुक्तत्वात् वाक्यभेदः कीदृशः अस्ति विकल्पापादकः वाक्यभेदः अस्ति अतः अयं वाक्यभेदः अयुक्तः इत्येव किञ्च गत्यन्तरमपि नास्ति अत्र इति कृत्वा त्रीन् वृणीते इति विध्यतिरिक्तस्य सर्वस्यापि स्तुतिलक्षकत्वाश्रयणेन त्रीन् वृणीते इत्येव विधिः इति अङ्गीकार्यम् अन्यथा वाक्यभेदादिकं स्यात् अनुपपत्तिरपि अस्ति अनुपपत्तिः पूर्वं प्रदर्शित एकं वृणीते इत्यस्य विधायकत्वेव आर्षें वृणीते इत्यस्यापि विधायकत्वेव अनुपपत्तिरस्ति वाक्यभेदः भवति त्रीन् वृणीते इत्यस्य विधायकत्वे एव न भवति अतः तस्यैव विधित्वम् अन्यस्य सर्वस्यापि अर्थवादत्वं सर्वस्यापि स्तुतिलक्षकत्वं तत्र स्वीक्रियते अतः तस्य पदैकवाक्यतया विध्यन्वयादेकवाक्यत्वं सम्पादनीयम् भिन्नं वाक्यमित्यादि वक्तुं न शक्यते अतः पदैकवाक्यतयैव एकवाक्यत्वं सम्पादनीयम् विधायकतये इति एकं वृणीते इत्यादीनाम् एकत्वादिविधायकतया इत्यर्थः विधायकतया भिन्नवाक्यत्वस्य विकल्पापादकतये इत्यस्ति विधायकतया इत्यस्य एकं वृणीते इत्यादीनाम् एकत्वादिविधायकतया एकं वृणीते इत्यस्य एकत्वविधायकत्वम् यदि स्वीक्रियते तर्हि भिन्नवाक्यत्वेन विकल्पः स्यात् इत्येव भिन्नवाक्यत्वस्य नाम वाक्यभेदस्य विकल्पापादकतया एकत्वादीनां सर्वेषामपि शास्त्रविहितत्वेन समबलत्वाद् विकल्पः स्यात् तदापादकतया इति विकल्पापादकत्वं नाम कथम् एकत्वादीनां सर्वेषामपि शास्त्रविहितत्वम् यस्मादिदम् एकं वृणीते इति पृथग् वाक्यं पृथग् विधिरिति भवति तथा सति वाक्यभेदः प्रामाणिकः अस्ति तस्मात् एकं वृणीते इति विधिना एकत्वस्य विधानं द्वौ वृणीते इत्यनेन द्वयोः वर्णं विधीयते इत्येवं वक्तव्यम् तथा सति सर्वेषां तावत् शास्त्रेण प्राप्तिरस्ति इति कृत्वा समबलत्वाद् विकल्पः स्यात् प्रमाणयोः समबलत्वमस्ति अनन्तरं प्रमेयोः दृष्टार्थता अस्ति इति कृत्वा विकल्पः स्यात् अतः तादृशविकल्पापादकतया अनुपपत्तेः वाक्यभेदस्य अनेकाख्यातसत्त्वे अन्यत्र दोषत्वेपि प्रकृते अनुपपन्नत्वात् तादृशवाक् भिन्नवाक्यत्वस्य अनुपपत्तेः
भिन्नवाक्यत्वम् अत्र नाङ्गीकार्यमित्येवम् अभिप्रायः। अतः अनुपपत्तेः अत्र वाक्यभेदः न ग्राह्यः इति अगत्या गत्यन्तराभावेन अन्या गतिर्नास्ति इति कृत्वा वाक्ये प्राशस्त्यलक्षणयापि एकवाक्यत्वाङ्गीकरणमित्यस्ति। वाक्ये त्रीन् वृणीते इति विध्यतिरिक्ते सर्वस्मिन् वाक्ये नाम सर्वस्मिन् अपि आर्ष्यं वृणीते इत्याद्यारभ्य न पञ्चाति वृणीते इति पर्यन्तं यो यः भागः तत्र मध्ये त्रीन् वृणीते इत्येकं त्यक्त्वा अन्यानि यानि पञ्चवाक्यानि तेषां तत्र स्तुतिलक्षकत्वं स्वीक्रियते। तदतिरिक्तः सर्वोऽप्यर्थवादः एव। अत्र विकल्पापत्तिभिः एकवाक्यत्वं स्वीक्रियते। जर्तिलवाक्ये तु निरुक्तरीत्या वाशब्दबलेन तत्त्वम् इति भावः। ततः अन्ततो गत्वा जर्तिलवाक्यस्थले वाशब्देन एकवाक्यत्वप्रतीतिः अत्र विकल्पापत्तिभिः एकवाक्यत्वं स्वीक्रियते इत्येवं रीत्या स्थलद्वये अन्यथा अस्माभिः स्वीकरणं क्रियते। ननु यजमानवाक्ये इव एकस्मिन्नेव पदे लक्षणाश्रयणं युक्तम् अत आह नहीति। नहि तत्र यजमानः परस्तरः इति वद् एकस्मिन् पदे लक्षणाम् अङ्गीकृत्य लक्षितप्राशस्त्यस्य इतरपदार्थेऽन्वयः सम्भवति तस्तत्र वाक्ये एव लक्षणा इति। यजमानः परस्तरः इत्यस्मिन् स्थले यादृशी गतिः तादृशी गतिरत्र नास्ति तदत्र उच्यते। यजमानवाक्ये यथा एकस्मिन्नेव पदे लक्षणा स्वीकृता तद्वदत्र स्वीकर्तुं न शक्यते तत्र जर्तिरजवाग्वावा एकं वृणीते इति स्थलद्वये तत्र नाम स्थलद्वये इतरपदार्थे अन्वयः यजमानशब्द समानाधिकरणत्वात् प्रस्तरादिशब्दस्य तत्र सा रीतिः आश्रयितुं सुशका प्रकृते समानाधिकरणपदाभावात् एकस्मिन् पदे लक्षणाश्रयणे लक्षितस्य इतरपदार्थे अन्वयस्य असम्भवात् समुदायलक्षणा एव शरणमिति भावः। यजमानशब्दस्थले यजमानः प्रस्तरः इति समानाधिकरण्येन निर्देशः अस्ति समानविभक्तिकतया निर्देशः अस्ति इति कृत्वा एकेन पदेन प्राशस्त्यमिति यदि लक्ष्यते चेत् प्रशस्तः इत्यदि अंशः लक्ष्यते चेत् तत्र अध्यार्थ अस्त्याख्यातार्थे अन्वयम् अङ्गीकृत्य पार्ष्टिकः अभेदान्वयः तत्र वक्तुं शक्यते इत्यासीत्। अतः तत्र प्रस्तर सा रीतिः आश्रयितुं सुशक प्रकृते तावत् समानाधिकरणशब्दो नास्ति एकं वृणीते द्वौ वृणीते इत्यादि समानाधिकरणशब्दो नास्ति इति कृत्वा एकस्मिन् पदे लक्षणा प्राशस्त्यलक्षणां स्वीकृत्य लक्षितस्य इतरपदार्थान्वयः इति वक्तुमेव न शक्यते इति कृत्वा समुदाये नाम पदसमुदाये वाक्येव लक्षणा स्वीकर्तव्या उपसंहरति अत इति पदलक्षणायाः असम्भवात् इत्यर्थः। पदेन एकेन पदेन प्राशस्त्यं लक्षयितुं न शक्यते अत्र निरुक्तस्थलद्वये एवञ्च तत्र वाक्ये एव लक्षणा तत्र नाम स्थलद्वये वाक्ये एव लक्षणा स्वीक्रियते। एवञ्च यजमानवाक्ये पदे लक्षणा वाक्यैकवाक्यतया च अन्वयः जर्तिलादिवाक्ये तु सा वाक्ये लक्षणा पदैकवाक्यतया च विध्यन्वयः इत्येतावता ग्रन्थेन प्रतिपादितम्। यजमानवाक्ये तावत् पदे लक्षणा वाक्यैकवाक्यता च पदे प्राशस्त्यलक्षणा वाक्यैकवाक्यता विधिना सह वाक्यैकवाक्यता जर्तिलवाक्ये अनन्तरम् आर्षे मृणीते इत्यादि स्थले तु वाक्ये प्राशस्त्यलक्षणा पदैकवाक्यतया च विधिना सह अन्वयः इत्येवम् अत्र व्यवस्था काचन सम्पादिता। तत्र अनयोः नाम व्यवस्था नाम एवं निरूपणद्वयमस्ति क्वचित् वाक्यैकवाक्यता क्वचित् पदैकवाक्यता। तत्र वाक्यैकवाक्यता को भवति पदैकवाक्यता को भवति इति विवेकः अग्रे क्रियते। विध्यर्थवादयोः वाक्यैकवाक्यत्व पदैकवाक्यत्वयोर्नियामकम् विध्यर्थवादयोर्मध्ये को वाक्यैकवाक्यत्वं को पदैकवाक्यत्वम् इत्यनयोर्नियामकं किम् इत्येवम् उक्त्वा विधिवादनिगमनं क्रियते। तेन यत्र एकस्मिन् पदे प्राशस्त्यलक्षणाम् अङ्गीकृत्य तस्य इतरपदार्थान्वयम् अङ्गीकृत्य वाक्यार्थपर्यवसानं तत्र अर्थवादविध्योः वाक्यैकवाक्यता। प्रथमतः को वाक्यैकवाक्यते इति निरूप्यते। यत्र एकस्मिन् पदे प्राशस्त्यलक्षणाम् अङ्गीकृत्य इतरपदार्थान्वयम् अपि अङ्गीकृत्य वाक्यार्थस्य पर्यवसानं वक्तुं शक्यते। अत्र पुनः वाक्यभेदादि दोष विकल्पापत्पादक वाक्यभेदादि दोषः यत्र नास्ति
इति तदेव एकस्मिन् पदे प्राशस्त्ये यजमानपदे प्राशस्त्यलक्षणम् अङ्गीकृत्य इतरपदार्थान्वयः अपि तत्र वक्तुं शक्यते। यजमानः प्रस्फुरन् आदित्ययूपः इत्यादिषु स्थलेषु वाक्यार्थस्य पर्यवसानं तत्र भवति इति कृत्वा बाधकमपि किञ्चित् नास्ति। विकल्पापत्तिर्वा अथवा वा शब्दः एकवाक्यत्व सम्पादक वा शब्दो वा नास्ति इति। अतः तत्र अर्थवादविध्योः विध्यर्थवादयोः वाक्यैकवाक्यता स्वीक्रियते। यत्र तु न तथा तत्र सर्वत्र वाक्ये एव प्राशस्त्यलक्षणम् अङ्गीकृत्य पदार्थविधया उपस्थितस्य तस्य विध्याख्यातार्थे एव अन्वया विध्यर्थवादयोः पदैकवाक्यता एव इति युक्तम् उत्पश्यामः। यत्र तु न तथा एकस्मिन् पदे प्राशस्त्यलक्षणम् अङ्गीकृत्य इतरपदार्थान्वयः स्वीकर्तुं न शक्यते। तत्र सर्वत्र वाक्ये एव प्राशस्त्यलक्षणम् अङ्गीकृत्य समग्रस्य वाक्यस्य प्राशस्त्यलक्षण इति स्वीक्रियते। अतः पदार्थविधया उपस्थितस्य तस्य प्राशस्त्यमिति कश्चित् पदार्थः लक्षणे उपस्थितः पदार्थः। अतः पदार्थविधया सः उपस्थितः अस्ति। तस्य विध्याख्यातार्थे विध्यर्थे एवम् अन्वयात् नाम विधिबोधकः साख्यातं तदर्थे भावनायाम् इत्यर्थः। अन्यत् विधौ इति न, भावनायाम् आर्तभावनायाम् एव अन्वयात् तत्रैव अन्वयः स्वीक्रियते इति विध्यर्थवादयोः पदैकवाक्यतैव युक्ता इति युक्तम् उत्पश्यामः। अयमेव युक्तः प्रकारः इत्येवम् अन्ततो गत्वा तत्सिद्धं लिङ्गादिवाच्या शाब्दीभावना प्राशस्त्यज्ञानाद्यनुगृहीत इष्टसाधनत्वादि आक्षेपमुखेन मुख्यविशेषभूतायाम् आख्यातार्थकृता वन्वेति इति। अन्ततो गत्वा विधिवादस्य निगमनं लिङ्गादिवाच्या शाब्दीभावना लिङ्गादिना शाब्दीभावना उच्यते। अत्र आदिमप्रभृतिव्यञ्जन्तनामश्चेत् तार्किकाणां मतस्य खण्डनं कृतमस्ति। इष्टसाधनत्वं कृतसाध्यत्वं बलवदनिष्ठानुबन्धित्वम् इत्येतत् तृतीयं विध्यर्थः इत्यादि तस्य खण्डनमपि तत्र अभिहितं। तेन लिङ्गादिवाच्या शाब्दीभावना एव इत्यंशः तत्र महता प्रबन्धेन व्यवस्थापितः आसीत्। शाब्दिभावना एव लिङ्गर्थः इत्यादि निरूपितं। तत्र अन्वये सम्बन्धः एवञ्च स्वमते कः दोषो भवति इत्येवमपि तस्य स्वरूपमपि मतचतुष्टयमादाय शाब्दभावनायाः स्वरूपमपि चिन्तितम्। अन्वये सम्बन्धः कः इत्यपि अन्वयः अपि कथं लभ्यते इत्यपि तत्र निरूपणं कृतमस्ति। निषेधस्थलेपि विशेषतः निरूपणं कृतं। तदनुरोधेन प्राशस्त्यस्य विचारः तत्र आरब्धः। प्राशस्त्यज्ञानाद्यनुगृहीत प्राशस्त्य तस्याः अपि शाब्दभावनायाः अंशत्रयं वर्तते। तत्र प्राशस्त्यमिति कर्तव्यतात्वेन स्वीक्रियते प्राशस्त्यज्ञानात्। अतः तेन अनुगृहीता इयं शाब्दीभावना प्राशस्त्यस्य मध्ये प्रसङ्गात् प्राशस्त्यस्य स्वरूपमपि प्राचीनमतानुरोधेन नवीनमतानुरोधेन दृष्टं तस्य अन्वयः इत्याद्यपि का अपेक्षा उपयोगः कः इत्यादि विचारः कृतः। अतः इष्टसाधनत्वादि आक्षेपमुख्यमिदमुख्यमस्ति। इष्टसाधनत्वम् अन्यलक्ष्यमस्ति। आक्षेपद्वारा शाब्दभावना इष्टसाधनत्वम् अनुमापयति। अतः इष्टसाधनत्वं न विध्यर्थः इत्यंशः द्योत्यते। अतः आक्षेपमुखेन मुख्यविशेषभूतानाम् आख्यातार्थकृता वन्वेति। मुख्यविशेषभूताया भावना आख्या का इति चेत् आख्यातार्थकृतिः तस्यां कृतौ शाब्दभावना अन्वेति इत्यंशः अत्र विधिवादे निरूपितः इति खण्डदेवे विरचिते भाट्टरहस्ये विधिवादस्य। कुत्र पदे लक्षणा कुत्र वा सा वाक्ये इत्यत्र निष्कृष्य व्याप्तिं दर्शयति तेनेति। को पदे लक्षणा को वाक्यलक्षण इत्यादि वक्तुम्। एकस्मिन् पदे यजमान इत्यादि एकस्मिन् पदे लक्षणम् अङ्गीकृत्य अपरपदार्थान्वयः इत्यादि तस्य लक्षितस्य प्राशस्त्यस्य एकस्मिन् पदे प्राशस्त्य तस्य इतरपदार्थान्वयम् इत्यस्ति। लक्षितस्य इतरपदार्थान्वयं प्रस्तरादौ इतरपदार्थे अन्वयं स्वीकृत्य इत्येवं वाक्यार्थपर्यवसानं यत्र भवति कथं यजमानकार्यकारित्वसमानजातीयकार्यकारित्ववान् प्रस्तरः इति बोधस्य पर्यवसानं वक्तुं शक्यते। तत्र वाक्यैकवाक्यता
प्रस्तरः प्रशस्तः तेन बर्हिरुपरि साधयेत् इत्यादिरीत्या वाक्यैकवाक्यता स्वीकर्तुं शक्यते। यत्र तु जर्तिलवाक्यादौ द्वितीयं यत्र तु न तथा जर्तिलवाक्यं वा भवतु एकं वृणीते इति वा वाक्यं भवतु तत्र न तथा एकपदे लक्षणया वाक्यार्थपर्यवसानं न भवति। एकस्मिन् पदे प्राशस्त्यं लक्षयित्वा तस्य कथञ्चित् क्रियां द्वारीकृत्य अपरपदार्थे पार्ष्टिकबोधः वेलायाम् अन्वयः इत्याद्यपि वक्तुं न शक्यते। तत्र तस्य प्राशस्त्यस्य वाक्येव लक्षणमङ्गीकृत्य पदार्थवेदना उपस्थितस्य तस्य नाम प्राशस्त्यस्य विद्याख्यातार्थे एव अन्वयादित्येवमस्ति। पदैकवाक्यता एव प्रशस्तः पयोहोमः प्रशस्तं त्रित्ववर्णम् इत्यादि रीत्या जर्तिलवाक्ये तावत् प्रशस्तः पयोहोमः इति अनन्तरम् एकं वृणीते द्वौ वृणीते इत्यस्मिन् स्थले प्रशस्तं त्रित्ववर्णम् इत्यादि रीत्या तत्र पदैकवाक्यता स्वीक्रियते। एवं शाब्दभावनायाः इतिकर्तव्यताकाङ्क्षा अर्थवादलक्षितप्राशस्त्यान्वयेन शमनीया इति प्रक्रान्तमर्थं प्रतिपाद्य विधिप्रकरणार्थम् उपसंहरति तत्सिद्धमिति। शाब्दभावनायाः या इतिकर्तव्यताकाङ्क्षा वर्तते स अर्थवादेन लक्षितं यत् प्राशस्त्यं तदन्वयेनैव इतिकर्तव्यताकाङ्क्षायाः शमनं सम्पादनीयम् इति इत्येवं निरूप्य प्रक्रान्तः अर्थः विधेः निरूपणं तत्प्रकरणार्थम् उपसंहरति तत्सिद्धमित्येवं विधिवादस्य तदुत्तरकाले भावनावादः अस्ति। तदग्रिमकक्षायां पश्यामः। नमस्कारः।